Get
Swami Namaha, Mahalakshmi Namaha, Sri Mahavishnu Namaha.
सकाप्ते अस्मिन् वर्तमाने व्यवहारिके चान्द्रमानेन प्रभवादे षष्ठे संवत्सराणां मध्ये विजयनाम संवत्सरे दक्षिणायने हेमन्ते ऋतौ पुष्यमासे कृष्णपक्षे एकादश्यां शुभतिथौ वासरः वासरत्व अद्य स्थिरवासर युक्तायां शुभनक्षत्र शुभयोग शुभकरण एवं गुण सकल विशेषेण विशिष्टाय अस्य वर्तमानाय शुभतिथौ अस्य यजमानस्य ज्येष्ठ नक्षत्रे वृश्चिक राशौ जातस्य मंजुवांगलवर्मणः यजमानस्य आरुद्र नक्षत्रे मिथुन राशौ जातायाः रमेश्वांगलवर्मणः यजमानस्य विशाख नक्षत्रे तुला राशौ जातायाः आरुद्रवांगलवर्मणः यजमानस्य अपवर्णे नक्षत्रे मेषराशौ जातस्य नयनतारा पालसिंहवर्मणः यजमानस्य पुष्यमे नक्षत्रे कर्कटक राशौ जातस्य सुरप्राजु साई प्रवीण शर्मणः यजमानस्य कुमारस्य रोहिणी नक्षत्रे वृषभ राशौ जातस्य प्रजातायाः प्रशान्तीनाम्याः यजमान्यायाः रोहिणी नक्षत्रे वृषभ राशौ जातस्य जातायाः साई प्रज्ञानाम्याः यजमानकुमार्याः स्वाति नक्षत्रे तुला राशौ जातस्य साई प्रणव धर्मणः यजमानस्य पुनर्वदो नक्षत्रे कर्कटक राशौ जातस्य हीरो बचानी वर्मणः यजमानस्य हस्त नक्षत्रे कन्या राशौ जातस्य प्रगसित गौ वर्मणः यजमानस्य आश्लेष नक्षत्रे कर्कटक राशौ जातायाः लावण्याकर नाम्याः यजमान्यायाः हस्त नक्षत्रे कन्या राशौ जातस्य राजकर वर्मणः यजमानस्य कुमारस्य रोहिणी नक्षत्रे वृषभ राशौ जातस्य जातायाः वन्दनाकर नाम्याः यजमान्यायाः पूर्वप्रोक्तवरा नक्षत्रे कुम्भराशौ जातस्य सुरेंद्र कुमार रेड्डी वर्मणः यजमानस्य अश्विनी नक्षत्रे मेघराशौ जातायाः लक्ष्मी स्वप्नानाम्याः यजमान्यायाः रोहिणी नक्षत्रे वृषभ राशौ जातस्य साई गुणरंजन रेड्डी वर्मणः यजमानस्य उत्तर प्रोष्ठपदा नक्षत्रे मीन राशौ जातस्य जातायाः आदित्य साई रेड्डी नाम्याः यजमान्यायाः अपवर्णे नक्षत्रे मेघराशौ जातस्य श्रीसानाम्याः यजमान्यायाः उत्तर प्रोष्ठपदा नक्षत्रे मीन राशौ जातस्य सेल्वराज चंद्रशेखर वर्मणः यजमानस्य अनुराधा नक्षत्रे वृश्चिक राशौ जातायाः शिवबाल कालीमुत्तु वर्मणः यजमानस्य स्वाति नक्षत्रे तुला राशौ जातस्य विघ्नेश्वर वर्मणः यजमानस्य अनुराधा नक्षत्रे वृश्चिक राशौ जातस्य संतोष गले वर्मणः यजमानस्य
युवराज शर्मणः अतगवानस्य पुष्यमे नक्षत्रे कर्कटरादौ राधत्य नवनीत कृष्णवर्मणः असगवानस्य पुनर्वदो नक्षत्रे मित्ररादौ राधायाः कवितानां याः अतगवान्यायाः मूलनक्षत्रे धनुर्रादौ राधत्य कृष्णदेववर्मणः अतगवानस्य आवयोः सह कुटुम्बयोः सर्वावेक सिद्ध्यर्थ श्री वैकुंठ एकादशी अध्य श्रीमन् नारायण परिपूर्णता अनुग्रह प्राग्नित्यर्थ अक्षय पुण्यलोक प्राप्त्यर्थ अतगवानस्य सह कुटुम्बयोः शरीरे वर्तमान वर्धष्यमान योगोः सबरे तद्दोष परिहारार्थ संलग्नाः अपेक्षित आदे जातीनां नवानां ग्रहाणां शुभ अनुकूलता सिद्ध्यर्थ ये ये गृहाः शुभ इतरतारेण स्थिताः स्थैस्तैः क्रियमाण करिष्यमाण सोचते भाविते आगामि वर्तमान वर्धष्यमान योगोः सबजले तद्दोष परिहारार्थ श्री लक्ष्मी नरसिंह स्वामिदेवता उद्देश्य लक्ष्मी नरसिंह स्वामिदेवता परिपूर्णता अनुग्रह गणाधिपत्यर्थ जपहोमयज्ञ कर्म करिष्ये वरुणाय नमः सकलाराधनेः स्वार्थिका वा भगवानादवर्धनः Amen.
face east or north direction and do 3 namaskaram. You need to fall down to the Bhuma Devi earth and do the 3 namaskaram. First namaskaram, please fall down. Narayanaya Vidmahe Vasudevaya Devahe Tanno Vishnu Prachodayate. Please stand up. Now fall down for second namaskaram. Vishnu Raranamade Vishnu Prishtamade Vishnu Snaptresto Vishnu Syorade Vishnu Dravamade Vaishnavamade Vishnave Tva. So please fall down for the third namaskaram. Tat Vishnu Paramamadago Sudavatsante Surayah Devi Sakshoradago Tattiprado Vipanyavo Jagravago Sasyavandate Vishnu Yat Paramamadago